श्रीपरमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము అష్టమ స్కంధ పరిచ్ఛేదము 27వ దశకము కూర్మావతార వర్ణనము. దుర్వాసాసురవనితాప్త దివ్యమాల్యం శక్రాయ స్వయముపదాయ తత్ర భూయః నాగేంద్ర ప్రతిమృదితే శశాపశక్రం కాక్షాంతిస్త్వదితర దేవతాంశజానాం శాపేన ప్రథితజరేథ నిర్జరేంద్రే దేవేష్వప్యసురజితేషు నిష్ప్రభేషు శర్వాద్యాః కమలజమేత్య సర్వదేవా నిర్వాణప్రభవసమం భవంతమాపుః బ్రహ్మాద్యైస్తుతమహిమా చిరం తదానీం ప్రాదుష్యన్వరదపురః పరేణ ధామ్నా हे देवादितिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवति दानवैः सुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथ वासुकिं वरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् शुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोधेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्मे झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्तपुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्